ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಶ್ರೀ ಭಗವದ್ಗೀತೆಯ ಹನ್ನೊಂದನೆಯ ಅಧ್ಯಾಯದ ಶ್ಲೋಕಗಳನ್ನು ಇಲ್ಲಿ ಮುಂದುವರಿಸುತ್ತಿದ್ದೇನೆ ಲೀಲಿ ಗ್ರ ಸಮಾನಃ ಸಮಂತ ಲೋಕಾನ್ ಸಮಗ್ರ ಮದ ತೇಜೋ ತೇಜೋವಿರಾಪೂರ್ಯ ಜಗತ್ ಸಮಗ್ರಂ ಭಾಸಸ್ಥೋಗ್ರಥಮ್ ಪ್ರತಂ ಪಂಥಿ ವಿಷ್ಣು मूवत्त अख्या इमेको भवानुग्ररूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिं श्रीभगवान् उवाच मूवत्यरणे श्लोक कालोऽस्मि लोकक्षयकृत्प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपित्वां न भविष्यन्ति सर्वे एव स्थिताः इप् मूरु तस्मा तस्मात् त्वमुत्तिष्ठ यशो लभस्वः जित्वा शत्रून् भुङ्क्त्वा राज्यं समृद्धं मयि वैते निहता पूर्वमेव निमित्तमात्रं मात्रं भव सचिन् मूवत् नाकु द्रोणं च भीष्मं च जयद्रथं च कर्णं तथा न्यानपि योधविरान् मया हतांस्त्वं जहि मा व्यतिष्ठायुधश्व जेतासि रणे सपत्नान् सञ्जयोवाच एतच्छ्रुत्वा वचनं केशवश्य कृताञ्जलिर्वे पवान किरीटी नमस्कृत्वा भूय एवा कृष्णं स सगद्गदं भीतभीतः प्रणम्यः मूवत्तार्ने अर्जुन अर्जुनोवाच स्थाने ऋषिकेश तव प्रख्याति प्रकीर्तः जगत्प्रदृश्यत्यनूरजते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमश्यन्ति च सिद्धसङ्गः मूवत्यलु कस्माच्छते नमेर् नमेर्न महात् महात्मन् गरीयसे ब्रह्मणोप्यादिकर्ते अनन्तदेवेश च त्वमक्षरं सदशत्वपरं यतः

पुनश्च भूयो भूयोऽपि नमो नमस्ते नमः पुस्तात् पुस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव शर्व अनन्तर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि वर्ष सर्वं सखेति मत्वा प्रसवं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमाद येन वापि नलवत्तेरडु यच्छावाहासार्थमसत्कृतोषिविहारशय्यासनभोजनेषु एको तव्याप्यच्युत तत्समक्षं तत्क्षामये त्वामहं प्रमेयं नलवत्मूरु पिताशिलोकस्य ममस्य पूज्यश्च गुरुर्गरीयान् न त्वं न त्वत्समोऽस्त्यभ्यधिककुतो कुतोन्यो लोकत्रयेप्य प्रति प्रभाव तस्मात् प्रणम्य प्रणिदाय कायं प्रसादये त्वामहमीषमेजं पितेव पुत्रस्य सखेव सत्कु प्रियप्रियाम प्रियाहारसि प्रिया हारसि अदृष्टपूर्वं ऋषितोष्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीदेवेश जगन्निवास नलवत्तारु किरीटनं गदीनां चक्रहस्तामिच्छामि त्वां दृष्टमहं तथैव तेनैव रूपेण ना चतुर्भुजेन सहस्रबावो भवविश्वमूर्ते श्रीभगवान् उवाचा मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं नलवत्यण्टु न वेदयज्ञाद्य दयनैर्न दानैर् न च क्रियाभिर्न तपोऽपिरुग्रे एवं रूपशक्य अहं नृलोके द्रष्टुं तदन्नेन क्रो कुरु प्रवीरः नल्वत्र माते व्यथा व्यथामाच विमूढभावो दृष्ट्वा रूपं घोरमिद्रुङ्गमेदं रूपे तभिप्रीतमना पुनस्त्वं तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यार्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूया आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यवपूर्माहात्मा अर्जुन उवाच दृष्टेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेवा प्रकृतिं गतः श्रीभगवानुवाच सुदर्शमिदं रूपं दृष्टवानसि यन्ममा देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणा नाहं वेदैर्न तपसानदानेन त्यज्यया शक्यम् एवमिदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्य अहमेव विन्दोऽर्जुन ज्ञातुं दृष्टौ तत्त्वेन तत् තත්වේන ප්‍රවේෂ්ටුම් චපරන්තපහා. මත්කර්මක කෘන් මත් පරමෝ මත්භක්ත සංගවර්ජිතහ නිර්වයිර සර්වභූතේශය සහමාමේති පාඩව. ඉති ඉති තත්ස සිිති ශ්‍රී මත්භගොත් ගීත උපනිචත්සූ බ්‍රහ්ම විද්‍යායාම යෝග ශාස්ත්‍රයේ ශ්‍රී ක්‍රष් ර්ජන සම්මාදය විශ්වරූපදර්ශන යෝගනාම ඒ අදශොද්‍යායා සම්පෝඩම්. ಇಲ್ಲಿಗೆ ಮುಗೀತು ಮುಂದಿನ ಭಗವದ್ಗೀತೆ ಹನ್ನೆರಡನೇ ಅಧ್ಯಾಯವನ್ನು ಮುಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಧನ್ಯವಾದಗಳು ನಮಸ್ಕಾರ